श्रीगुरुभ्यो नमः हरिः ओम् गणपतिं हवामहे कविं कवीनामुपमस्तवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानि शृण्वन्नो दिव्यैरसाधनम् श्रीमहागणाधिपतये नमः प्रणो देवी सरस्वती वाजेभिर्वाजनीपते विनामविद्रिकपत् महासरस्वत्यै नमः ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीगुरुभ्यो नमः हरिः ओम् शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलाम् ॐ देवी नादवसन्त देवास्तां विश्वरूपाः पशवो पतन्ति मन्त्रसमर्थं गुहानादेन रवाकस्मान्नवदुष्टतयत् अयं मुहूर्तः शुभमुहूर्तो अस्तु शुभमुहूर्तकाले सूर्याधीनान्नवानां ग्रहाणां ये ग्रहाः अत्यन्त आनुकूल्यता फलसिद्धिरस्तु मनोरथपरं पुत्रपौत्रप्रवर्धनम् तस्मात् शिवं मे शान्तिं प्रयच्छते अपने संस्कार చేసుకోండి ఫలదానకల్పోక్త సంపూర్ణ సకల ఫలాప్తిరస్తు विषेत्वार्ध्यत्वावायवस्थदेवावस्तविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्याय खमग्नियादेव भागवोर्जस्वदे प्रजावलीरणमीवायक्ष्मामावस्तेन ईशमागजनुं सरोग्रस्य हेतुपरिपूर्णक्तु ध्रुवास्मिन् गोपदोस्यादभक्वेर्यजमानस्य पशून् पाहि भद्रङ्कर्णे विष्णुनयामदेवाः भद्रं पश्य माक्षिभिर्जत्राः स्तुष्टुवांगस्तनोभिः निषेमदेवहिरण्यधायुः इन्द्रवृत्तश्रवाः स्थिरपूषा विश्ववेदाः स्थिरस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शान्ति शान्ति शान्तिः ॐ तच्छंयो रावणेमहे यज्ञाय यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः वल्लिकादुभेषजं शन्नास्तु त्रिपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः शान्ति राजावरणो ध्रुवं देवो बृहस्पतिः ध्रुवन्द्रश्चाग्न्यश्च राष्ट्रं धारयतां ध्रुवं वन्दनमोत्तस्सु बहुमोत्तोऽस्तु सुप्रतिष्ठितमस्तु कुङ्कुमं काञ्चनं दिव्यं कामिन्यां कामसम्भवं कुङ्कुमेनाशुदशम्भ अथ शान्तिं प्रयच्छ मे आचम्य प्राणानायम्य रूपाभ्यां या देवी सर्वमङ्गलां संस्मरणार्थं सां सर्वगौर्यमङ्गलं शुक्लाम्बरधरं विष्णुं हृदवर्णं दुर्भुजं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्गं गजाननमहर्निशं एकदन्तं भक्तानामेकदन्तमुपास्महे सत्यं सुदन्तदेवताराफलं इन्द्रफलं तदेव विद्याफलं देवफलं तदेव लक्ष्मीमदे देवयुगं स्मरामि इन्द्रयोगेश्वर कृष्णात्रमात्रभर्तरः श्रीर्जयो भूतिद्रमाणे धर्मतिर्ममः स्मरे सकलकल्याणं भाजनं यत्र जायते पुरुषस्तमकं नित्यं व्रजामि शरणं हरिं सर्वथा सर्वकार्येषु नास्ति तेषां मङ्गलो तेषां जगस्तो भगवान् मङ्गलागतं हरिः लाभस्तेषां जयस्तेषां यतस्तेषां पराभवः तेषामिन्देवरस्यामो हृदयस्तो जनार्दनः भावनामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामश्री महासरस्वती महासरस्वरूपिणी श्री महालक्ष्मी देवी आवाहन श्री सूक्त पूजा करिष्ये ఈ మనసులో ఏమైనా ఇంకా సంకల్పంగా ఉంటే కోరుకుని వినాయకుడికి నమస్కారం చేసుకుంటాం ఓం लक्ष्मी श्रीरसमुद्धराजतनयां श्रीरङ्गधामेश्वरी आसीभूत समस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्थगणाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां मां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीवसुदाय श्रीवरधमूर्तये नमो नमः सिद्धि बुद्धि समेत श्री वरसिद्धि विनायक स्वामी देवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि नवरत्नगतदेव मूषिकवाहनं समर्पयामि कलशाराधनं च करिष्ये पादयोः वाद्यं समर्पयामि हस्तयोः समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि तदङ्गकलशाराधनं च करिष्ये
कलशस्योपरि हस्तं निधाय ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रस्तमाश्रितः रुद्रस्तः ब्रह्मा मध्ये मातृगणः स्मृतः चक्षौ तु सागराः सर्वे सप्तद्वीपावसुन्दराः सामवेदपितरवणः गङ्गेश्वरसहिताः सर्वे कलशाकुसमाश्रिताः ॐ गङ्गे जमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं करो ॐ मायादुते पूजार्थमक्षयकारकः कलशोदकेन पूजाद्रव्याणि देवात्पर्णतं प्रोक्ष कलशेषु धावति पवित्रे परिशिष्यते यज्ञेषु वर्धते आपो वा इदगं सर्वं विश्वा भूतान्यप प्राणाव आपः आप नमापमृतमापः सम्भ्राणाप विराढापः स्वराढापश्चन्दागस्यापो ज्योतिगस्याप यशोगस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्त्वर आप ॐ आयान्तु देव पूजार्थममदक्षयकारकः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः आपोषिष्ठापजभवस्तानमूर्ध्येतधातनायरणागिरक्षसे वश्वरमोरदस्तस्य दादेवः सुधीरिपमातरः स्मारङ्घनामयश्चिक्षुजाय जन्मथा आपोदनगथा जनः पुण्डरीकाक्ष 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 पुनातो आभो निर्विघ्नेन प्रथमाप्त्यर्थम् महागणाधिपति स्मरणपूर्वक पूजाञ्च करिष्ये लक्ष्मी गणपतये नमः అనుకుంటూ గణపతిని 3 సార్లు మనసులో ధ్యానం చేసుకోండమ్మా ఓం అసునీతే పునరస్మాచక్షుపుణ ప్రాణిహణో దేహి భోగో జగత్పశ్యేమ సూర్యముక్షరం దమనమదే మృళయా స్వస్తి అమృతం వై ప్రాణామృతమావ ప్రాణానేవ యదా స్థానమక్రయతే శ్రీ మహాగణపతిదేవతాభ్యో నమః సాంగం సాగరం సమాహరం సుక్తే పద్మే పుత్రవరవార సమేత అస్మిన్ కలశే శ్రీ మహాగణపతిమావాహయామి స్థాపయామి పూజయామి శ్రీ మహాగణపతిదేవతాభ్యో నమః ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి ఆవాహనం సమర్పయామి నవరత్నగృదేవ మూషికవాహనం సమర్పయామి ఒకసారి కలశంలో నీళ్ళు చూపించుకొని పెట్టేసేయండి పాదయో బాధ్యం బాధ్యం సమర్పయామి సంవర్ఘ్యం సమర్పయామి ఆదమనీయం సమర్పయామి స్నాపయామి పుండరీకాక్ష పుండరీకాక్ష పుండరీకాక్షాయ నమః స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి అభివస్త్రా సంవత్సరానిరశాపితేనో సుతగా పూయమానః భక్తవేదో హిరణ్యాభుష్పాదేవదేవతాభ్యో నమః వస్త్రార్థే అక్షతాని సమర్పయామి శ్రీగంధాన్ ధారయామి రోమేకం పరమం పవిత్రం ప్రజాపతిర్గస్థానం పురస్తాద్ ఆయుష్మద్యం ప్రథమం లిప్రం విజ్ఞాపవేదం ఫలవస్తేరః దేవతాభ్యో నమః యజ్ఞోపవేదార్థే అక్షరాణి సమర్పయామి శ్రీగంధాన్ ధారయామి అంధద్వారాంతరాదర్శాం నిత్యపుష్టాం కరీషణి ఈశ్వరేం సర్వభూతానాం దామివ పట్మయే శ్రియో దేవతాభ్యో నమః దివ్యశ్రీ సందరం సమర్పయామి ఆయనేతే పరాగణే దూర్వారోహంత పుష్పిణీ హృదాశ్రుండరీ గాఢసముద్రస్య గృహాయ మే శరణార్థే ఆభరణార్థే సర్వాభరణాని సమర్పయామి నమః రంభాయ నమః స్కందపూర్వజాయ నమః శ్రీ సిద్ధి బుద్ధి సమేత పరసిద్ధి వినాయక స్వామి దేవతాభ్యో నమో నమః షోడశనామ పూజాని సమర్పయామి గణపతి దానం సురపతిబంధం సుందరరోగ్యం సురచితమణిమకుటం
लम्बोदरवरकुञ्जासुरकृतकुङ्कुमवर्णधरम् श्वेतशृङ्गं मोदकहस्तं प्रीतिसफलसफलम् नयनत्रयवरणाघाभूषितनानगणपतिदं तत्तत्नयनत्रयवरणाघाभूषितनानगणपतिदं तत्तत्नानगणपतिदं तत्तत्नानगणपतिदम् धवलितजलधर धवलितचन्द्रं फलिमलकिरणविभूषितगड्ढं तनुदन विशुहर शूलकपालं हर हर शिव शिव गणपतिमभयं हर हर शिव शिव गणपतिमभयं श्रीसिद्धि बुद्धिसमेत श्रीवरसिद्धिविनायक स्वामी देवताभ्यो नमो नमः नानाविधवरबलपत्रपुष्पाष्टोत्तरध्वजपूजां समर्पयामि नानाघण्टे संवदाग्नेयस्त्रवदेवानां धूपोऽयं प्रतिगृह्यताम् महादेवदेवताभ्यो ॐ प्रोक्ष्य प्रोक्ष्य पुण्डरीकाक्ष पुण्डरीकाक्ष सत्यं प्रत्ययवचिञ्चामि अवतवस्तु अवतवस्तुवदे स्वाहा श्रीमहादेवताभ्यो नमः नारिकेलकदलीफलान्नैवेद्यं निवेदयामि ॐ प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा स्वाहा धने स्वाहा मध्यमध्यमानेकं समर्पयामि प्रक्षालयामि प्रक्षालयामि श्रद्धाजमयं समर्पयामि भोगे परेशकर्पूरे नागवल्लेतलेरिगतं वदनवायुक्तं ताम्बूलं श्रीमहागणेशाभ्यो नमः ताम्बूलं समर्पयामि अथमेतामेतनीराजनं दर्शयामि ओम प्राणपतये नमो गणपतये नमः प्रमदपतये नमः रक्षान्धारयामि नमस्करोमि जय भोले गणपति ओम सुभदष्टे गदन्तष्टे कपिलो गजगणनिका लम्भोदरश्री गणविघ्नराज गणभिः केतर्गणाध्यक्ष पालचन्द्रो गजाननः कन्दश्वरगण हिरण्यस्कन्दभोभः सीतानामानि अपरेस्मयादिभि आरम्भे विवाहे प्रवेशे निर्गमेतदा ग्रामे सर्वकार्येषु विघ्नस्तस्थिरजायते चपणसत्वदन्त महाकाय कोटि सूर्य समप्रभा निर्विघ्नं कुरमे देव सर्व कार्येषु सर्वदा एकदन्त स्वरूपाय महा गणपतये नमो नमः शिवागणदेवताभ्यो नमः वेदोत्तरमन्त्रं स्वाहां समर्पयामि आत्मलक्षणमस्कारान् भगवान् भगवती सर्वात्मनः एतत्सर्वं सिद्धि बुद्धिसमेत सिद्धिविनायक स्वामी देवता दिव्य चरणारविन्दार्पणमस्तु जय भोले गजानन महाराज की एकतोडितः दिवेदः सर्वपरिषदति दुर्गाणि विश्वानामेव संहङ्करितात्मिक्निः अग्निवर्णां तपसा ज्वलन्तीं वैरोदने कर्ममले प्रतिष्ठां दुर्गां देवीं अस्मान् स्वस्तिभिर्दुर्गाणि विश्वा शरुत्वी बहुलानगुर्वी भवातो गायदयायशय्याः विश्वानिनो दुर्गः जातवेदस्सिन्धन्ननावादरितादिपर्षे अग्नेत्रिवन्मनधा कृणानास्माकं भाग्यविदातरूणाः प्रतनाचितगोसामानमुग्रभग्निगुम्हदेव परमात् सभस्तात् सडपरिषदति दुर्गाणि विश्वाक्षामक्षेम अदुरितात्तिक्निः ज्ञोषिकमेत्वात्परेषु दयाच्चहोदानं यच्च सत्से वाञ्छाज्ञेदनवं विप्रयस्वास्मभ्यञ्जसो भगवायजस्व ॐ हृद्यष्टमगजोनिषिक्तन्दवेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमविसंवसानो वैष्णवेन्द्रगैहवादयन्दाध्यायनाग विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् अस्तेऽस्तु महामागे श्रीपीठे सुरपूजिते शङ्करक्रगदाहस्ते महालक्ष्मी नमोऽस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवे महालक्ष्मी नमोऽस्तुते श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देवताभ्यो नमः
सागं सागरं दवारं जलक्ते भक्ते भक्तपरासमेनो श्रीगणेश श्री महालक्ष्मीदेवतावाहयामि स्थापयामि पूजयामि सत्फलगंडि पद्मासने पद्मकरे सर्व लोकैक पूजिते नारायणी प्रिये देवी सुप्रीता भव सर्वथा महादेव्ये च विद्महे विष्णु पत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् महादेव्ये च विद्महे कुसुमा पुत्रै च धीमहि तन्नो वासवी प्रचोदयात् कात्याय नाय विद्महे कन्या कुमारी धीमहि तन्नो दुर्गी प्रचोदयात् हंसाय विद्महे परम हंसाय धीमहि तन्नो हंसः प्रचोदयात् ओम लक्ष्मी क्षीरसमुद्भराजनयां श्रीरंगधामेश्वरी आसे भूतमस्तदेव वनिदां लोके गदेपाङ्कुरा श्रीमन्मन्थगराक्षलब्धविभवब्रह्मेन्द्र गङ्गाधरा मां त्रैलोक्यकुटुम्बिनीं सहजां वन्दे भुवनप्रियां बुद्धलक्ष्मीर्मोक्षलक्ष्मीर्धयलक्ष्मी सरस्वती लक्ष्मीर्वरलक्ष्मी प्रसन्ना मम सर्वदा अंकुशराजमवेदमुद्राङ्गरेर्वहन्तीं कमलासनस्था सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके त्र्यम्बके देवी नारायणी नमोस्तुते श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देवदेवताभ्यो नमो नमः ध्यायामि ध्यानं समर्पयामि मनसा स्मरामि ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचितहेम सिंहासनं समर्पयामि पादयोः पाठ्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि स्नापयामि ओम हिरण्यवर्णां हरिणीश्वरनरदस्तुजां हिरण्मये लक्ष्मी जातवेदमावः जातवेदो लक्ष्मी मनपगामिनी हिरण्यं विन्देयं गामश्वं विरुजानहं स्नानानन्तरं शुद्धात्मनीयं समर्पयामि वस्त्रार्थमक्षतान् समर्पयामि तथा पुष्पैः पूजयामि ओम तामज्ञवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलैर्जुष्टां रुद्धां देवीं शरणं प्रपद्ये दर्शनसेनः अस्त्राध्यक्षतां समर्पयामि शुक्तिभासामलाज्येष्ठां लक्ष्मीर्नाशयाम्यहं नभवदवर्तिं सर्वान्यर्मकमेग्रः महादेवदेवताभ्यो नमः आभरणार्थं अक्षतां समर्पयामि यज्ञपदार्थमक्षतां समर्पयामि उपैतवान् देवधरकीर्तिश्चरणसः प्रादुर्भूतस्तु राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिभासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभवदमसमर्थिं च सर्वान्यर्मकमेग्रहात् गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्गदेशनीम् ईश्वरेण धर्मभूतानां तामेव वक्मये श्रियो श्रीमहाश्वेताभ्यो नमः गन्धान्धारयामि विशंसत् आयते भराये भोर्वारहन्तपुष्पिणी हेरदाश्रुण्डरी गाढसमुद्रस्य गृहायिमे अलङ्करणार्थे आवरणार्थे सर्वाभरणानि समर्पया ॐ श्रीं ह्रीं त्वमालक्ष्मी नमः ॐ श्रीं ह्रीं क्लीं मन्त्रलक्ष्मी नमः ॐ श्रीं ह्रीं क्लीं मायालक्ष्मी नमः ॐ श्रीं ह्रीं क्लीं मतिप्रदायी नमः ॐ श्रीं ह्रीं क्लीं मेधालक्ष्मी नमः ॐ श्रीं ह्रीं क्लीं मोक्षलक्ष्मी नमः ॐ श्रीं ह्रीं क्लीं महीप्रदायी नमः ॐ श्रीं ह्रीं क्लीं वित्तलक्ष्मी नमः ॐ श्रीं ह्रीं क्लीं मित्रलक्ष्मी नमः ॐ मधुलक्ष्मी नमः भाग्यलक्ष्मी नमः कार्यलक्ष्मी नमः कीर्तिलक्ष्मी नमः कर्पूराय नमः कन्यालक्ष्मी नमः कौशलक्ष्मी नमः भाग्यलक्ष्मी नमः भाग्यलक्ष्मी नमः कलाप्रदाय नमः जयलक्ष्मी नमः धनलक्ष्मी नमः गृहलक्ष्मी नमः गुणप्रदाय नमः जयलक्ष्मी नमः जयलक्ष्मी नमः जयप्रदाय नमः भाग्यलक्ष्मी नमः जयलक्ष्मी नमः जयलक्ष्मी नमः भक्तिप्रदाय नमः संभवाय नमः लक्ष्मी नमः लक्ष्मी नमः लक्ष्मी नमः मोक्षप्रदाय नमः
विष्णु वक्षस्थलस्थिताय नमः सुभिलक्ष्मी नमः श्रीलक्ष्मी नमः ब्रह्म विष्णु शिवात्मिकाय नमः आयुर्लक्ष्मी नमः ध्यान संपन्नाय नमः ओम श्री ह्रीं क्लीं श्री महालक्ष्मी नमो नमः ऐश्वर्ये नमो नमः श्री महाकाली महालक्ष्मी महासरस्वती सोत्रिपुष्टिनां दिव्यपरिमलधूपवाक्राभयामि आत्माय कर्णे लक्ष्मीं पिङ्गलां पद्ममाले चन्द्रामिरण्मयीं लक्ष्मीं झालगजमावः परिमलधूपवाक्राभयामि साक्षात् ज्योतिष्वरवन्दीवं दर्शनं शुद्धादर्पयामि ब्रह्मण्ये स्वाहा मध्ये मध्ये वाणीयं समर्पयामि उत्तराभूषणं समर्पयामि हस्ता प्रक्षालयामि अधो प्रक्षालयामि मुखे शुद्धादिवलीयं समर्पयामि अथा महामङ्गलवेदोपनीराजनं दर्शयामि पूर्णाय कर्णे लक्ष्मीं सुवर्णां मेघमालिनीं चन्द्रामिरण्मयीं लक्ष्मीं झालगजमावहामहाजालवेदो लक्ष्मीं वरमयामि यस्याग्रण्यं विन्ध्येयं प्रभोजङ्गारोधास्यश्वान्ध्येयं गृहाणः महालक्ष्मी देवताभ्यो नमः ताम्बूलं समर्पयामि तेरे ही दोनों गाए भारती ओ मैया हम सब पुकारे तेरी आरती अम्बे तू है जगदम्बे काली जय दुर्गे कप्पर वाली तेरे ही दोनों गाए भारती ओ मैया हम सब पुकारे तेरी आरती तेरे भक्त जनों पर मैया भीड़ पड़ी है भारी तेरे भक्त जनों पर मैया भीड़ पड़ी है भारी दानव दल पर टूट पड़ो माँ करके सिंह सवारी दानव दल पर टूट पड़ो माँ करके सिंह मांगे हम धन और दौलत ना चांदी ना सोना ना मांगे हम धन और दौलत ना चांदी ना सोना हम तो मांगे माँ तेरे मन में एक छोटा सा कोना हम तो मांगे माँ तेरे मन में एक छोटा सा कोना सब पे करुणा बरसाने वाली विपदा मिटाने वाली सतियों के सतों को संवारती ओ मैया हम सब उतारे तेरी आरती माँ और बेटे का इस जग में बड़ाई निर्मलता था माँ और बेटे का इस जग में बड़ाई निर्मलता था पूत कपोत सुने है पर ना माता सुने कुमाता पूत कपोत सुने है पर ना माता सुने कुमाता सब पे अमृत बरसाने वाली सबको हर्षाने वाली दुखियों के दुखों को संवारती ओ मैया हम सब उतारे तेरी आरती अम्बे जगदम्बे काली जय दुर्गे कप्पर वाली तेरे ही गुण गाए भारत ओ मैया हम सब उतारे तेरी आरत बोल जगदम्बे माता की जय महाकाली महालक्ष्मी महाधरस्देवताभ्यो नमो नमः इंद्रान्द्रवदानिदानि प्रदक्षन्ते प्रदक्षिणपदे पदे पुण्यहं पुण्यकर्माहं पुण्यात्मा पुण्यसम्भवा मां कृपया देवी शरणागतवत्सला अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष परमेश्वरी रक्ष रक्ष जगदीश्वरी आयुर्देहि यशोदेहि श्रियं देहि सौख्यं देहि पुत्रां देहि पौत्रां देहि प्रपौत्रां देहि देहि मे परमेश्वरी देहि मे जगदीश्वरी आत्मप्रदक्षिण नमस्काराय समर्पयामि पूजया भगवान् भगवती सर्वात्मनः एतत्फलं श्री महालक्ष्मी देवता दिव्यचरणारविन्दार्पणमस्तु मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वरी यत्पूजितं मया देवी परिपूर्णं ददस्तु ते
अनया पूजया भगवती सर्वात्मकः येन सर्वं श्रीमहालक्ष्मीदेवता दिव्यचरणारविन्दार्पणमस्तु तल्ली అనేసి యొక్క శ్లోకాన్ని చెప్పడమా మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం తదస్తుతే అనయా పూజయా భగవాన్ భగవతి సర్వాత్మకः ఏతత్ ఫలం శ్రీ మహాలక్ష్మీ దేవతా दिव्यचरणारविन्दार्पणमस्तु दिवसे प्रातः काल समये महागणपति सहित आदित्यादि नवग्रह सहित इंद्रादि अष्टदिक्पालक देवता सहित द्वादश गायत्री सहित रुद्र सहित श्री वराह लक्ष्मी नरसिंहस्वामी हवनाख्यं कर्म करिष्ये सुरेश नरसिंह माधव मुकुंद मधुसूदन मुरारे वाम नरसिंह शरणं भवनदानां कामदधिनिखिलकारणनमयं कामवशेष नरसिंह कालमपरेश नरसिंह अष्टकमिदं सकलपातभयज्ञं कामदमशेष दुरितं मयरिबुद्धं यः परिसुतं मयरिबुद्धे गच्छति पदं स नरसिंह गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नादिभिश्चेदसादनज्ञ स्वाहा श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा नमः राजपदये नमः गणपतये नमः प्रमथपदये नमस्ते स्तम्भधराय एकदन्ताय विघ्नविनाशिने सुवसुदाय श्रीवरदमूर्तये नमो नमः स्वाहा ॐ राजपतये नमः गणपतये नमः प्रमथपतये नमस्ते अस्तम्भधराय एकदन्ताय विघ्नविनाशिने सुवसुदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमः राजपदये नमः गणपतये नमः प्रमथपदये नमस्ते स्तम्भधराय एकदन्ताय विघ्नविनाशिने सुवसुदाय श्रीवरदमूर्तये नमो नमः स्वाहा ॐ
प्रवहमतके नमस्ते अस्तिरम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तके नमो नमः स्वाहा नमोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तके नमो नमः स्वाहा नमः गणपतये नमः प्रमथपतये नमस्ते अस्तिरम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा ओम राधवतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तिरम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमः राधवतये नमः गणपतये नमः प्रमथपतये नमस्ते अस्तिरम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा ओम राधवतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तिरम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा नमः राधवतये नमः गणपतये नमः प्रमथपतये नमस्ते अस्तिरम्बोदराय एकदन्ताय विघ्नविनाशने शुभसदाय श्रीवरदमूर्तये नमो नमः स्वाहा आनन्दाय विद्महे वक्रतुण्डाय धीमहि आनन्द प्रचोदयात् स्वाहा आनन्दाय विद्महे वक्रतुण्डाय धीमहि आनन्द प्रचोदयात् स्वाहा स्वाहा आनन्दाय विद्महे वक्रतुण्डाय धीमहि आनन्द प्रचोदयात् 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 स्वाहा वक्रतुण्डमहाराज गुणेश्वरप्रभा निर्विघ्नं सर्वकार्ये सर्वदा स्वाहा वक्रतुण्डमहाकाय गुणेश्वरप्रभा निर्विघ्नं गुरुमे देव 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 सर्वकार्येषु सर्वदा स्वाहा वक्रतुण्डमहाकाय गुणेश्वरप्रभा निर्विघ्नं गुरुमे देव सर्वकार्येषु सर्वदा स्वाहा सिद्धि बुद्धि समेत श्रीवरसिद्धिविनायकाय स्वाहा सिद्धि बुद्धि समेत श्रीवरसिद्धिविनायकाय नमः आदित्याय सोमाय मंगलाय बुधाय सत्यसनित्यस्य राधे केतवे नमो नमः स्वाहा ओम आदित्याय सोमाय मंगलाय बुधाय सत्यसनित्यस्य राधे केतवे नमो नमः स्वाहा आदित्याय सोमाय मंगलाय बुधाय सत्यसनित्यस्य राधे केतवे नमो नमः स्वाहा सत्ये जलधा वर्तमानो निवेशकण्डपदं मध्यञ्च तेन सवितारदेनो देवाय भुवनविश्वं स्वाहा सूर्य अरिष्ठेतु संप्राप्य सूर्य पूजाञ्च कारयेत् सूर्य ध्यानं प्रवक्ष्यामि आत्मा पीडोप उपशान्तये सूर्य अरिष्ठेतु संप्राप्य सूर्य हवनाञ्च कारयेत् सूर्य ध्यानं प्रवक्ष्यामि आत्मा पीडोप उपशान्तये सूर्यग्रहाय नमः अंतु विस्तरसे ओम कृष्णेन सावर्तमानं नमः मर्त्यञ्जायं भूयार्धेनो देवाय भुवनविष्ठं स्वाहा सत्येन सावर्तमानो निवेशकं नमः मर्त्यञ्जायं सवितारदेनो देवाय भुवनविष्ठं स्वाहा सत्येन सावर्तमानो निवेशकं नमः मर्त्यञ्जायं सवितारदेनो देवाय भुवनविष्ठं स्वाहा तन्दोतं प्रणेमहे होरारं विश्वमेध सर्वस्य सर्वं स्वाहा सूर्यग्रहदोषनिर्दोषस्तु सूर्यग्रह अनुग्रह सिद्धिरस्तु तथास्तु चंद्र अरिष्ठेतु संप्राप्ते चंद्र हवनाञ्च कारयेत् चंद्र ध्यानं प्रवक्ष्यामि मनः पीडोप उपशान्तये चंद्रग्रहाय नमः मनस्मरणम् ओमाभ्यागस्व समेत देविश्वरस्तोम वृष्टिगं भवावाजुस्स संगतः स्वाहा आभ्यागस्व समेत देविश्वरस्तोम वृष्टिगं भवावाजुस्स संगतः स्वाहा आभ्यागस्व समेत देविश्वरस्तोम वृष्टिगं भवावाजुस्स संगतः स्वाहा समे सोमो प्रवेदन्दव विश्वानिमेषजा नित्य विश्वसंभ्रमाकस्य विश्वमेषे स्वाहा ओरेपमागसलिलाणि तक्षत्येकपदे द्विपदे साचतुष्पदे अष्टापदे नवपदे भववर्षे सहस्राक्षरा परमे स्वाहा देवता
प्रत्यदेवता से धनग्रहाय स्वाहा कुजा अरिष्ठेतु संप्राप्ते कुजा हवनांच कारयेत् कुजा ध्यानं प्रवक्ष्यामि रोग पीडोप उपशान्तये कुजग्रहाय नमः। नमस्कार गुरु ओम अद्यर्मोर्थादिवः तवत्पदे पृथिव्यायो वागम्रेदागं सुन्वदे स्वाहा अद्यर्मोर्थादिवः तवत्पदे पृथिव्यायो वागम्रेदागं सुन्वदे स्वाहा अद्यर्मोर्थादिवः तवत्पदे पृथिव्यायो वागम्रेदागं सुन्वदे स्वाहा तस्य वचनामयो हृदये वयामसि भावश्वं बोधयिष्वासमावृणाति दृशे स्वाहा स्योनाभृति भीमवान् अक्षराणि वेषणी यश्चारस्कर्म सप्तथा स्वाहा देवता प्रत्यदेवता सहिता अंगारग्रहाय स्वाहा अंगारग्रहाय नमः। यजमानस्य कुजग्रहदोषनिर्दोषोऽस्तु कुजग्रह अनुग्रह सिद्धिरस्तु तदास्तु। बुधा बुधा हरिष्ठेतु संप्राप्ते बुधा हवनांच कारयेत् बुधा ध्यानं प्रवक्ष्यामि बुद्धि पीडोप उपशान्तये బుధగ్రహాయ నమః. మనం ఏదైనా తెలిసి తెలియక మన వల్ల ఎదుటి వాళ్ళకి ఇబ్బంది కలిగింటే బుద్ధి తక్కువ ఇలాంటి పని చేశారని ఒక్కొక్కసారి క్షమించి నాకు బుద్ధిని ప్రసాదించాలి అనుకుంటూ బుధగ్రహాయ నమః శ్రీస్తున్నాం సార్. ఓం యస్మాగ్నే ప్రతిదారక్యేన విష్టాభూతే సర్వగుణే నామకించ పునఃక్రమగ్రస్వాపదరేయవానంతారాగం స్వేతంతుమేతస్వాహా యస్మాగ్నే ప్రతిదారక్యేన విష్టాభూతే సర్వగుణే నామకించ పునఃక్రమగ్రస్వాపదరేయవానంతారాగం స్వేతంతుమేతస్వాహా యస్మాగ్నే ప్రతిదారక్యేన విష్టాభూతే సర్వగుణే నామకించ పునఃక్రమగ్రస్వాపదరేయవానంతారాగం స్వేతంతుమేతస్వాహా విష్ణు విరక్తమే త్రేధాయ దేవతం अरिष्ठेतु संप्राप्ते गुरु हवनांच कारयेत् गुरु ध्यानं प्रवक्ष्यामि पत्नी पीडोप उपशान्तये గురువే నమః. మనం ఏదైనా కార్యం చేసేటప్పుడు అది విచూచాంచ కారయేత్ శుక్ర ధ్యానం ప్రవక్ష్యామి ఆయుః పీడోప ఉపశాంతయే శుక్రగ్రహాయ నమః. మనం ఏ పని చేసినా సరే ఎటువంటి కార్యానికి వెళ్ళినా సరే విజయోస్తంగా పూర్తవ్వాలనేసి శుక్రగ్రహాయ నమః అంటూ వేస్తున్నాం సార్. ఓం శుక్రంతే అంగ్యత్య జలంతే అంగ్యత్యశరోమయాని చౌరవాసే విశ్వాయ వసిస్వరామ భద్రాదే భూషణ్యేరాద్రస్తు స్వాహా వంతే అంగ్యత్య జలంతే అంగ్యత్యశరోమయాని చౌరవాసే విశ్వాయ వసిస్వరామ భద్రాదే భూషణ్యేరాద్రస్తు స్వాహా వంతే అంగ్యత్య జలంతే అంగ్యత్యశరోమయాని చౌరవాసే విశ్వాయ వసిస్వరామ భద్రాదే భూషణ్యేరాద్రస్తు స్వాహా ఆనే మాసదాయ సవత్తే మహాష్టమ రక్షస్య బంధనగరువామయ స్వాహా ఓం విశ్వదస్వధమామహేదనేభ్యః భక్తస్య పరం జలధరధామదేవత స్వాహా దేవదేవః దేవతా ప్రత్యదేవతా సహిత శుక్రగ్రహాయ స్వాహా శుక్రగ్రహాయ నమః. యజమానస్య శుక్రగ్రహదోషనిర్దోషోऽस्तु శుక్రగ్రహ అనుగ్రహ సిద్ధిరస్తు తథాస్తు. అరిష్ఠేతు సంప్రాప్తే శని పూజాంచ कारयेत् शनि ध्यानं प्रवक्ष्यामि प्राण पीडोप उपशान्तये शनैश्चराय नमः. మనం ఏ పనికి వెళ్ళినా సరే ఎటువంటి ఆటంకం రాకుండా ఈ యొక్క అనుగ్రహం వల్ల ఆ యొక్క కార్యం విజయవంతంగా పూర్తవ్వాలనేసి శనైశ్చరాయ నమః అంటూ వేస్తున్నాం సార్. ఓం శరణో దేవేర విష్ణుయావో భవంతు పీతకే శయ్యారవిష్టమందరస్వాహ దేవేర విష్ణుయావో భవంతు పీతకే శయ్యారవిష్టమందరస్వాహ దేవేర విష్ణుయావో భవంతు పీతకే శయ్యారవిష్టమందరస్వాహ సోమకో సుసుతయ బాలదుర్దావి యమగం భయజ్ఞశ్చక్తిదారం నమస్వాహ దేవదేదాన్యో విశ్వాజాతాని భరితావ హస్తమయజ్ఞస్యామదయారేణ స్వాహ శరగ్రహాగతం నమమాది దేవతా ప్రత్యతి దేవతా సహిత శనైశ్చరగ్రహాగ స్వాహా శనైశ్చరగ్రహాయ నమః. యజమానస్య శనైశ్చరగ్రహదోషనిర్దోషోऽस्तु శనైశ్చరానుగ్రహ సిద్ధిరస్తు తథా
तथास्तु अरिष्ठेतु संप्राप्ते राहु पूजाञ्च कारयेत् राहु ध्यानं प्रवक्ष्यामि चक्षुः पीडोप उपशान्तये మాకు ఇలాంటి శత్రువులు ఉండకుండా నీ యొక్క అనుగ్రహం చేయాలి రాహవే నమః అంటూ వేస్తున్నాడు సార్. ఓం జ్ఞానశిఖాభవదోది సదా వృధస్తఖా జ్ఞానశిఖాభవదోది సదా వృధస్తఖా జ్ఞానశిఖాభవదోది సదా వృధస్తఖా ఇందో పుష్టిరక్రమీత సతన్మానరం పునః सर्पेभ्यो येगेत मृदवे मनुष्येभ्यः सर्पेभ्यो नमो नमः स्वाहा देवता प्रत्यदेवता सहित राहुग्रहाय स्वाहा राहुग्रहाय नमः यजमानस्य राहुग्रहदोषो निर्दोषोऽस्तु राहुग्रह अनुग्रह सिद्धिरस्तु तथास्तु केत्वा अरिष्ठेतु संप्राप्ते केतु पूजाञ्च हवनाञ्च कारयेत् केतु ध्यानं प्रवक्ष्यामि ज्ञान पीडोप उपशान्तये स्वाहा चंद्रं रं प्रवीरं भरतश्चन्द्रश्चन्द्राभर्गुणदेवस्ता स्वाहा देवता प्रत्यदेवता सहिता केतुगणाय स्वाहा ओम राहवे स्वाहा केतुगणाय स्वाहा राहवे स्वाहा केतुगणाय स्वाहा नमः नमः आदित्याय सोमाय मंगलाय बुधाय च तस्मै केतवे नमः स्वाहा यजमानस्य आदित्याय नवग्रह दोषो निर्दोषोऽस्तु आदित्याय नवग्रह अनुग्रह सिद्धिरस्तु तथास्तु ओम नमस्ते रुद्रमन्यमभूतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामदे नमः स्वाहा या देशश्वतमा शिवं बभूव देधनो सर्व्यायानमदयानारुद्रमुनया स्वाहा या देरुद्रशिवा धरोरघोरारामकाशनी यानस्तनुवासिन्दमयाग्निशन्दाविशाखिषे स्वाहा अभिशङ्गिरजन्दास्ते भवत्स्वस्तमे याङ्गिरित्रदाङ्गुरुमाशिकं श्रीपुरुष स्वाहा शिवेरवणसात्तायनिसाच्छामदामसि या देशश्वतमाशिवं बभूव देधनो स्वाहा सर्वमित्यदेश्वतो समनासद सर्वान् जम्बयन् सर्वाश्रिगादुभाग्यः सेवानो रुद्राभिषुष्टाः सहस्रसोमेशा गोमेलयेमहे गोभा अदया हन्त्यायवनानां पदये वन्दने वाणिजालक्षाणां पदये नमो नमः स्वाहा तीर्थोषाया ग्रन्थय देवतेनां पदये नमो नमः स्वाहा व्याधिनीनां पदये नमः स्वाहा पदये नमो नमः स्वाहा
शुभशुभतये नमोग्राय भूता स्वाहा मंगलामहे सुगन्धिं पुष्टिवर्धनो वन्दना नित्यमुक्षेममृता स्वाहा मंगलामहे सुगन्धिं पुष्टिवर्धनो वन्दना नित्यमुक्षेममृता स्वाहा मंगलामहे सुगन्धिं पुष्टिवर्धनो वन्दना नित्यमुक्षेममृता स्वाहा वन्दना नित्यमुक्षेममृता स्वाहा मंगलामहे सुगन्धिं पुष्टिवर्धनो वन्दना नित्यमुक्षेममृता स्वाहा मंगलामहे सुगन्धिं पुष्टिवर्धनो वन्दना नित्यमुक्षेममृता स्वाहा मंगलामहे सुगन्धिं पुष्टिवर्धनो वन्दना नित्यमुक्षेममृता स्वाहा ओम स्वाहा मनुमृत्युर्निश्चत्वायुर्वर्धतां यजमानस्य मृत्युर्निश्चत्वायुर्वर्धतां सदा शिवं स्वाहा त्रजम्भरं यजामहे सुगन्धिं पुष्टिवर्धने मार्गमिभबन्धनान् मृत्योर्मुक्षीयमारुधात् स्वाहा घोरेभ्यो घोरेभ्यो घोरघोरद्रेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रनेतेभ्यो नमः स्वाहा ॐ वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय नमः नमो बलोत्मनाय नमो नमः स्वाहा ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादपदर्ब्रह्मणोदपदर्ब्रह्मा शिवो मे अस्तु सदाशिवो स्वाहा दुर्गां देवीं शरणमहं प्रपद्ये सुदर्शनसेन नमो नमः स्वाहा कुम्भारगानं जो अस्मान् स्वस्ति भेद दुर्गाणि विश्वा वाणिना दुर्गा जातवेदस्सिन्धन्ननावातहुदादिपुरुषे प्रदानाचितगो सहमानमुग्रमग्नगो मेव परमात् सधस्तात् सर्वपरिषद
शतत दुर्गाणि विश्वाख्यामध्येवादिमृतात्यग्निः स्वाहा अज्ञाशिकवेद्याद्धरेषु गणाच्चहोदानं यच्च सत्से स्वाञ्छाज्ञधनं विप्रयस्वास्मत्पिण्डसो भगवायुस्तु स्वाहा ओहिर्दष्टमयजानिषेक्तन्दवेन्द्रविष्णारणसञ्चरेमा नागस्य पृष्ठमपि संवसानो वैष्णवेन्द्रोगैरमदेन्तां स्वाहा आज्ञायणाय विद्महे कन्यकुमारधीमहि दुर्गे प्रचोदयात् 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 स्वाहा आज्ञायणं महाविष्णुं दुरन्तं सर्वजगतं संभवेशं मधुर्जन्नाभ्यं स्वाहा ओम ब्रह्मैरं महाविष्णुं दुरन्तं सर्वतोमुखं मृत्युर्मृत्युर्नाभ्यं स्वाहा वीरं महाविष्णुं दुरन्तं सर्वतोमुखं मृत्युर्मृत्युर्नाभ्यं स्वाहा वीरं महाविष्णुं दुरन्तं सर्वतोमुखं वीरं महाविष्णुं मृत्युर्मृत्युर्नाभ्यं स्वाहा वीरं महाविष्णुं दुरन्तं सर्वतोमुखं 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 मृत्युर्मृत्युर्नाभ्यं स्वाहा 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 नमस्ते अर्वदेवस्ताः तरस्वेवस्ताः देवसर्वप्रासादेः पूर्णावतिमुहूर्तः शुभमुहूर्तस्तु भगवत्याय नमस्ते दक्षिणाग्नये नमायाः मणीयाय महावेद्यै नमो नमः काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे सर्गापवर्गरूपाय यज्ञेशाय नमो नमः यज्ञेशाच्युतगोविन्द माधवानन्दकेशव कृष्णकृष्णो ऋषिकेशः वासुदेव नमोऽस्तु ते చెప్పండి యజ్ఞేశ అచ్యుత మాధవ అనంత కేశవ కృష్ణ కృష్ణ ఋషికేశ వాసుదేవ నమోస్తుతే పూర్ణాహుతిముత్తమాన్ జుహోదే సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి యథ వయం వై పూర్ణాహుతిః సత్యమేవ ప్రతిష్ఠతి శ్రీ మహాకాళీ महालक्ष्मी महासरस्वती स्वरूपिणी श्री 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 महालक्ष्मी देव्यै नमो नमः श्री पेट्टम्मतल्लि सन्निधानेन नवरात्रि महोत्सव षष्ठिमदिवसे प्रातः काले पूर्णाहुति समये ऋग्वेद प्रिय ऋग्वेद ममधारय स्वस्ति न इन्द्रो वृद्धश्रावा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु हरिः ओम् देवी देवोत्तमा भुवगी सार्वभौम अखिलाण्डकोटि ब्रह्माण्डनायकी श्री महाकाली महालक्ष्मी महासरस्वती
श्रीलक्ष्मीदेव्यै नमो नमः श्रीवृद्धम्मदल्लि सन्निधानेन नवरात्रि महोत्सव षष्टिमदिवसे प्रातःकाल पूर्णाहुतिसमये यजुर्वेदमवधारय प्रथमं मनस्तत्ताक सवितादिगः अग्ने ज्योतिर्गजाय पृथिव्याध्यावरदस्सु हरि ओम देवी देवोत्तमा देवकी सार्वभौमा अखिलाण्डकोटि ब्रह्माण्ड नायकी श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देव्यै नमो नमः श्रीवृद्धम्मदल्लि सन्निधानेन नवरात्रि महोत्सव षष्टिमदिवसे प्रातःकाल पूर्णाहुतिसमये सामवेद प्रिय सामवेदमवधारय वेदगे गृणाणो अभ्यदादगे निहोदा सत्सिवर्हिषे हरि ओम देवी देवोत्तमा देवकी सार्वभौमा अखिलाण्डकोटि ब्रह्माण्ड नायकी श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देव्यै नमो नमः श्रीवृद्धम्मदल्लि सन्निधानेन नवरात्रि महोत्सव षष्टिमदिवसे प्रातःकाल पूर्णाहुतिसमये अथर्ववेद प्रिय अथर्ववेदमवधारय शन्नो देवीरविष्टायावो भवन्तु वेदगे शय्योरविश्रावन्तु नः ओमित्यग्रे व्याहरेत इति पश्चात् नारायणायेति वरिष्ठाक्षरे नारायणागेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं वद वै नारायणस्याष्टाक्षरं वद मध्येते वै नारायणस्याष्टाक्षरं वद मध्येते सर्वमायरूपे षष्टिमदिवसे प्रातःकाल पूर्णाहुतिसमये सौराष्ट्ररागमवधारय रेवती रागम नटभैरवी शंकराभरण हनुमत्तोली चक्रवाकम मानसास्त्रम देवी देवोत्तमा देवकी सार्वभौमा अखिलाण्डकोटि ब्रह्माण्ड नायकी श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देव्यै नमो नमः श्रीवृद्धम्मदल्लि सन्निधानेन नवरात्रि महोत्सव षष्टिमदिवसे प्रातःकाल पूर्णाहुतिसमये ध्रुवतारमवधारय रूपकम् गणपति दानम मोधकरतमोधकं सदा विमुक्ति साधकं कलाधरवतं सगं विलासिलोकरक्षकं गणायकं विनाशिदैभदैत्यगं नताशुभाशुनाशकं नमामि तं विनायकं नतेतराति भीकरं नवोदितार्कभास्वरं नमस्सुरारिनिर्जरं नधातिकापदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं महेश्वरे तमाश्रयं वरं वरं
तमाश्रयं परं परं समस्तलोकशङ्करं निरस्तधित्वकुञ्जरं धरे धर वरं वरे भवद्दमक्षरं कृपाकरं क्षमाकरं मुधाकरं यशस्करं नमस्कृतं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमाचनं चिरञ्चनोद्विभाजनं पुरारिपूर्वानन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयाधिभूषणं तपोलदानवारणं भजे पुराणवारणं प्रणतस्ते विनायकहस्तिमुखम् सुरगणपति सुन्दरकेशं ऋषि गणपति यज्ञसमानम् भव गणपति पद्मशरीरं जय गणपति दिव्य नमस्ते गजमुखवस्त्रं गिरिजापुत्रं गणगुणमित्रं गणपति विषप्रियम् करधृतपरुषं गङ्गणपाणिं कबलितपद्मरुचिम् सुरपतिबन्धं सुन्दरनृत्यं सुरचितमणिमकुटम् प्रणमतदेहं प्रकटिततारं षट्धरितलमिदं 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 लम्बोधरवरकुञ्जासुरकृतकुङ्कुमवर्णधरम् श्वेतशृङ्गं मोदकहस्तं प्रीतिसफलसफलम् नयनत्रयवरनागाभूषितनाना गणपतिदं तत्तत्नयनत्रयवरनागाभूषितनाना गणपतिदं तत्तत्नाना गणपतिदं तत्तत्नाना गणपतिदं धवलितजलधर धवलितचन्द्रं परिमलकिरणविभूषितकट्टम् तनु विशुहर शूलकपालं हर हर शिव शिव गणपति मनोजं हर हर शिव शिव गणपति मनोजं పూర్ణావతిని అందరూ దర్శనం చేసుకొని పూర్ణ సర్వవైద్యం పూర్ణాహుతముత్తమాంజనేదే సర్వవైద్యం నమస్కారం చేసుకోండి పూర్ణాహుతముత్తమాంజనేదే సుప్రతిష్ఠితమస్తు
तथास्तु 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 या सन्देहस्य कामः ज्येष्ठराय ब्रह्मणा ब्रह्मणस्पद आनश्रमणो दिव्यैरसादनमहागणाधिपतये नमः प्रणो देवी सरस्वती वादेवजनीदेवते देवीनामविद्रेवतो श्रीमन्महासरस्वत्यै नमः देवीं वाचमते अनन्तदेवास्ता विश्वरूपा शिवानन्दे स्थानमन्दिरे सुमोदयमानन्दभागस्मान्मुक्तो अयं मुहूर्तस्तु मुहूर्तकाले सूर्याधीनानवानग्रहाण ये ग्रहाः अत्यन्तानुकूल्यताबलसिद्धिरस्ताः पूर्वार्थ संकल्प विधानेन एवं गणविशेषणं सिष्ठायामस्यां शिवदितो यजमानस्य यतो निदः दिवेदः फलपरिशुद्धागणेश्वरामेव सुन्दरिताचिग्निः तामग्निवर्णां तमसाज्वलन्तीं वैरोचनीं कर्मफले दुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिविरतुर्गाश्वा ओष्ठवृत्ति बहुलानं विवादोगायतयो पुरुषाणां सिंधुनावासुदादिवर्षे अग्ने देवन्मनसा गुणानो अस्माकं भवत्य विदाधूनां दुर्गा विश्वाक्षां देवो दुर्गां राजाधिराजाय साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु देवाय वै श्रवणाय महाराजाय नमः पुरुषेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठते राजाधिराजाय साहिने श्रवणाय कुर्महे शतमानं भवति शतायु पुरुषस्तेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति श्रीगद्धमदल्ले देवता संपूर्ण परिपूर्ण अनुग्रह कृपा कटाक्ष प्राप्तिरस्तु गणगणवस्तु वाहन उद्योग व्यापार दिनाभिवृद्धिरस्तु सकलैश्वर्य प्राप्तिरस्तु सर्व सौभाग्याभिवृद्धिरस्तु सत्यासन्तु यजमानस्य कामाः क्षेमा स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं श्री भवानी शंकर स्वामिनः संपूर्ण परिपूर्ण अनुग्रह कृपा कटाक्ष करुणा श्री अरुणाचलेश्वर स्वामी सहित परिपूर्ण अनुग्रह कृपा कटाक्ष श्री अरुणाचलेश्वर पार्वती सहित मरकथ लिंगेश्वर स्वामिनः संपूर्ण परिपूर्ण अनुग्रह कृपा कटाक्ष कल्याण सिद्ध्यर्थं नवरात्रि महोत्सव
वत्सल शिष्टमदिवसे प्रातःकाल श्री भवानी शंकर स्वामिनः सन्निधानेन विशेष नामार्चना पूजाञ्च आचार्य मुखेन अहं करिष्ये संकल्प संकल्पन मनसुलो भावना చేసుకొని ఈ యొక్క శ్లోకాన్ని చెప్పాలి. వాగర్థ వివ సంపృక్తౌ వాగర్థః ప్రతిపత్తయే జగతః పితరౌ వందే పార్వతీ పరమేశ్వరౌ శంభవే నమః. ఓం నిధనపదయే నమః నిధనపదాంతికాయ నమః ऊर्ध्वाय नमः ऊर्ध्वलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः सुवर्णाय नमः सुवर्णलिंगाय नमः दिव्याय नमः दिव्यलिंगाय नमः आत्माय नमः आत्मलिंगाय नमः शिवाय नमः महेश्वराय नमः शंभवे नमः पिनाकिने नमः शशिशेखराय नमः वाङ्हिने नमः विष्णुवल्लभाय नमः शिवविष्ठाय नमः अंबिकानाथाय नमः श्रीकंठाय नमः भक्तवत्सलाय नमः भवाय नमः सर्वाय नमः त्रिलोकेशाय नमः श्रीकंठाय नमः विग्रहप्रियाय नमः भस्मोद्भूतविग्रहाय नमः सामप्रियाय नमः सर्वमयाय नमः त्रयीमूर्तये नमः ओम ईशानाय नमः त्र्यंबके नमः त्रिपुरान्तकाय नमः त्रिकाग्निकालाय नमः कालाग्निरुद्राय नमः नीलकंठाय नमः मृत्युंजयाय नमः सर्वेश्वराय नमः सदाशिवाय नमो नमः. वागर्थ दिव संवृद्धौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरो वागर्थान्वसंवृद्धौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरो. कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. वागर्थान्वसंवृद्धौ वागर्थ प्रतिपत्तये जगदपितरौ वन्दे पार्वती परमेश्वरो. श्रीरमाचलेश्वर पार्वती सहितवर्गलिंगेश्वर स्वामी देवताभ्यो नमो नमः. महामंगलतेजोपदिव्यनीराजनं दर्शयामि रक्षां धारयामि नमस्करोमि. जय बोलो भवानी शंकर भगवान की जय. शतमानं भवति शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धान्यं धनं वशं भवत्प्रलाभं तदसंवत्सरं दीर्घमायुः सविता पश्चात् आश्रिता पुरस्ता आश्रितोत्तरात्ता आश्रिता धरात्ता आहुर्विधानस्सु सर्वदा आदिं सवितानो आरासतान् दीर्घमायुः. श्री पार्वती शमुका पंकजा पद्मबंधो शेषाभि देवा धनपूजिता पादपद्मा वल्ली क्षनाथा मम देवा करावलंबम. ओम आपोयिष्ठामजभवस्तानं ऊर्ध्वसाधना हेरणाय शिक्षते यवश्वरं वरस्तस्य वादयेहनः सदेव मातरः तस्मारङ्गनामभोजस्य क्षयाय जिन्मथः आपोजनयतार्जुनः. ओम भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षिभिर्यत्राः स्तनोभिः यशेम देवहिदञ्जनधार्युः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः. विशेषणविशिष्टायाम् अस्यां सुदर्शमानस्य गोत्रोद्भवस्य रामार्षगोत्रोद्भवस्य मधुसूदननामधेयस्य भारतीनाम्न्याः कृष्णानामधेयस्य सौजन्यादेवत्याः आराध्यादेवत्याः अक्षयनामधेयस्य अभिरामनामधेयस्य सह कुटुम्बानां सह बान्धवानां
सर्वकामानां क्षेमस्थैर्यधीर्यवीर्यविजय अभय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं कर्कोटकाय विद्महे सर्पराजाय धीमहि तन्नो नागराज प्रचोदयात्। ओम श्री लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः नन्ददेवशिष्टाभ्यां नमः श्रीसीतारामाभ्यां नमः रविभ्यो महाजनेभ्यो ब्राह्मणे नमस्ते महामायी श्रीपीठेश्वरभूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढे घोरासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते नमो नमोस्तुतेभ्यः दिव्य नीराजनं दर्शयामि रक्षां धारयामि नमस्कारं माता पूज्याय।
भगवन्नारायणाय वदारोमस्तरोमरोम गुणायोमैश्वर्य शीलाच्चलमधिकारिजय असङ्गेय कल्याण गुणगणां पद्मवनालयां भगवतीं श्रियं देवीं नित्यानपाणिनीं निरवध्यां देवीं अखिल जगन्मातरम् अस्मन्मातरम् अदरण्यशरण्याम् अनन्यशरणः शरणं प्रपद्ये देवी देवोत्तमात् देवकीश्वरमहान् अखिलाण्डकोटि ब्रह्माण्डनायकी श्रीमहाकाले महालक्ष्मी महासरस्वती स्वरूपिणी श्री महालक्ष्मी देवी देवता